വാരണാസി നഗരെ ഏകം ഗുരുകുലം തത്രേകഃ ഗുരുഃ മഹാപണ്ഡിതഃ വിദ്യാഭ്യാസാർത്ഥം തസ്യ ആശ്രമേ ബഹവഃ ശിഷ്യാः अपि तेन सह वसन्ति स्म. एकदा कश्चन तरुणः गोपालकः आश्रमम् आगतवान्. आश्रमे गोपालकं दृष्ट्वा शिष्याः आश्चर्यचकिताः. ते चिन्तितवन्तः आश्रमे गोपालकं किं करोति इति. गोपालकः पण्डितस्य समीपं गतवान्. सः उक्तवान्, आचार्य, अहं विद्याभ्यासार्थम् आगतवान्. सर्वे शिष्याः तत् श्रुत्वा गोपालकस्य परिहासं कृतवन्तः. परन्तु गोपालकं प्रीत्या दृष्टवान्. सः गोपालकस्य बुद्धिपरीक्षणार्थं पृष्टवान्, वत्स, देवः कुत्र अस्ति इति. गुरो, देवः कुत्र अस्ति, कृपया भवान् एव समाधानं वदतु इति उक्तवान्. सन्तुष्टः गुरुः, देवः सर्वत्र अस्ति, देवः सर्वव्यापी, भवान् बुद्धिमान्, अतः विद्याभ्यासार्थम् अत्रैव वसतु इति उक्तवान्. कथायाः निधिः रूपेण गुणस्य निर्धारं न करणीयं. धन्यवादः.